स्तपद्वेषस्य दुर्वदरखागोः अवस्थिरामखमभ्यस्तनुष्वमेधवस्तोकागमनगागमनगा मेधुस्तमसिमतमसिमोनस्वमना भव परमे मक्षाकुखण्डितानि कृत्यं वसान आचरपिनाकं भरदाग इत्विकिरितविलोहितनमस्तेऽस्तु भगवः यादिनः ये अन्येषु उपविध्यन्ति पात्रेषु उपदोदनानो ये पथामथर्क्षय इनमृता यद्युतः ये तीर्थानि प्रचरन्ति सुकान्दो निषङ्गिणः ये तावन्तश्च भूयागुंसश्च दिशो रुद्रागतिष्ठिरे तेषां सहस्रयोजने पथन्वानि धर्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये एन्तरिक्षे ये दिविगेषामन्नं वातो मरुषमशमस्तेभ्यो दशप्राचेर त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिवबन्धनानि मृद्गोर्मुक्षीयमामृताः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिवबन्धनानि मृद्गोर्मुक्षीयमामृ भामश्च मेमश्च मेम्भश्च मे जेमा च मे महिमा च मे वरिमा च मे पृथिमा च मे वर्ष्मा च मे द्राभुजा च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वसश्च मे ऋषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्कमानं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यं च मे सुगं च मे सुपथं च अर्थं च अर्थश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे सिं च मे मुतिश्च मे प्रियं च मे कामश्च मे सोमनस शीलं च मे रजश्च अर्थं च मे मृतं च मे यक्ष्मं च मे नामकच्च मे जीवादुश्च मे दीर्घाकुत्वं च मे मित्रं च मे भजं च मे सुगं च मे सकनं च मे सौषा च मे सुदनं च मे ऊर्च मे वों शान्तिः एते सहस्रमगतं वासामृतोमर्त्यागहन्तवेतान् यज्ञस्य मागगा सर्वानमगजामहि मृत्यवे स्वाहा प्राणानां ग्रन्थिरसरुद्रोमा विशान्तकः तेनान्नेनाप्यागस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि शरमाधमार्पणमस्तु पार्थं ज्वलते ज्योतिरहमस्मै ज्योतिर्ज्वलति ब्रह्माहमस्मै योऽहमस्मै ब्रह्माहमस्मै ब्रह्माहमस्मै अहमेवाहमान्युहं दत्तामरुणश्च मन्युः भियं दधानाहृदयेषु चित्रमःपराजितासो अपनिलयशीतनोऽस्तु ज्योतिस्नानं समर्पयामि फलोदकस्नानं समर्पयामि मङ्गलकल्याणं समर्पयामि पञ्चामृतस्नानं समर्पयामि सपरानन्तरं शुद्ध आचमनीयं समर्पयामि